धनतेरस की हार्दिक शुभकामनाएं। पूजन याचना करने के बाद लास्ट में क्षमा याचना जरूर करना चाहिए। कोई भी पूजा करने के लिए ये क्षमा याचना जरूर करिए। आवाहनम ना जानम ना जनम विसर्जनम पूजा कर्म ना जानम क्षम्यताम परमेश्वर। मंत्रहीनम क्रियाहीन भक्तिहीनम सुरेश्वर मया यत् पूजितं देव परिपूर्ण तदस्तु में। अपराध सहस्राणि क्रियन्ते अर्निशं मया दोषोऽयमिति मां मत्वा क्षमस्व परमेश्वर। विधेहि देव कल्याण विधेहि विपुलात् श्रियं रूह देहि ज्यं देहि यशो देहि दिशो दे जाहि। यस्य स्मृता चा नमोक्त्वा तपो यज्ञ क्रियादिषु न्यून संपूर्ण्या याति सद्यो वंदे तमच्युतम। अनेक ध्या विद्योपचार द्रव्याकृत पूजनीयम श्री धन्वंतरी देव प्रीत्याम श्री धन्वंतरी देवार्पणम अस्तु।